शुभमान सूच रन कल्हन स्नानं च दिव्यांबरमार्न विभूषि मृगमदा मोदाकित चंदनम जाती चंबकपत्रचित पुष्प धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यता सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं ब्रह्मफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विर्चितं भक्त्या प्रभो स्वीकुरु छत्रम् चामरयोर्युगम् व्यजनकम् चादर्शकम् निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतम् च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा एतत्समस्तम् मया सङ्कल्पेन समर्पितं तव विभो पूजागृहाण प्रभो आत्मा त्वम् गिरिजामतिः सहचराः प्राणा शरीरम् गृहम् पूजा ते विषयोपभोगरचनानिद्रासमाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिस्तोत्राणि सर्वा गिरो यद् यत् कर्म करोमि तत तदखिलं शंभो तव आराधनम् वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् विहितमहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्री महादेव शंभु जय जय करुणाब्धे श्री महादेव शंभो श्रीम्शंकराचार्य विरचित शिवमान